శ్రీమాత్రే నమః. మూకపంచశతి స్తుతి శతకంలోని 31వ శ్లోకము నుండి 40వ శ్లోకం వరకు. మరకతరుచాం ప్రత్యాదేశం మహేశ్వర చక్షుషాం అమృతలహరీపూరం పారం భవాఖ్యపయోనిధేః సుచరితఫలం కాంచీభాజో जनस्य पचेलिमं हिमशिखरिणो वंशस्यैकं वतं समुपास्महे प्रणमनदिनारम्भे कम्पानदी सखितावके सरसकवितोन्मेषः पूषा सतां समुदञ्चितः प्रतिभट महाप्रौढा प्रोद्यत्कवित्वकुमुद्वतीं नयति तरसा निद्रामुद्रां नगेश्वर कन्यके शमितजडिमारम्भा कम्पातटे निकटे चरी निहतदुरितस्तोमा सोमार्धमुद्रितकुन्तला फलितसुमनो वाञ्छा पाञ्चायुधी परदेवता सफलयतु मे नेत्रे गोत्रेश्वर प्रियनन्दिनी मम तु धिषणा पीड्या जाड्यातिरेककथं त्वया कुमुदसुषमा मैत्री पात्रिवतंसितकुन्तलां जगति सक्षमितस्तम्भां कम्पानदीनिलयामसौ श्रयति हि गलत्तन्द्रा चन्द्रावतंसधर्मिणीम् परिमलपरिपाकोद्रेकं पयोमुचिकाञ्चने शिखरिणि पुनर्द्वैधीभावं शशिन्यरुणातपम् अपि च जनयन् कम्बोः लक्ष्मीमनम्बुनिकोऽप्यसौ कुसुमधनुषः काञ्चीदेशे चकास्ति पराक्रमः पुरदमयि तुर्वामोत्सङ्गा स्थलेन रसज्ञया सरसकविता भाजां काञ्चीपुरोदरसीमया तटपरिसरैर्निहाराद्रेः वचोभिरकृत्रिमैः किमिव न तुलामस्मच्चेतो महेश्वरि गाहते नयनयुगळीमास्पाकीनां कदानुफले ग्रहीं विदधति गतौ व्याकुर्वाणा गजेन्द्रचमत्क्रियां मरकतरुचो माहेशाना घनस्तननमृताः सुकृतविभवाः प्राञ्चः काञ्चीवतं सदुरन्धराः मनसि जयशः पारम्पर्यं मरन्दझरीस्रुवां कविकुलगिरां कन्दं कम्पानदीतटमण्डनम् मधुरललितं मत्कं चक्षुर्मनीषी मनोहरं पुरविजयनः सर्वस्वं तत्पुरस्फुरुते कदा शिथिलिततमो लीलां नीलारविन्दविलोचनां दहनविलसत्फालां श्रीकामकोटिमुपास्महे करधृतलसच्छूलां कामारिचित्तमनोहरां मनसिज कृपालीलां लोलालकामलिकेक्षणाम् कलालीलाशाला कविकुलवचः कैरववनी शरज्योत्स्ना
धारा शशधर शिशुश्लाघ्यमुकुटी पुनीतेनः कम्पापुलिना तटसौहार्दतरला कदा चक्षुर्मार्गम् कनकगिरिधानुष्कमहिषी